अहम् अष्टपूर्वामृतमद्यामस्तिनाद प्रबोधिनीं श्रियं देवीं उपप्पये शैर्मा देवीं सुता कां सोऽस्मितां हिरण्यप्राकारामाद्रां चलसीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां नोपप्पये श्रियं चन्द्रां प्रभातां विशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदाराम् तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोजिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य पदानि तपसानि दन्तुमायान्तरायाश्च वायुः लक्ष्मीः उपैतुमान् देवः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे शुद्धिवासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नदमे गृहात् नन्दद्वारां दुरादर्शान् नित्यपुष्टां करीषिणीं शरीं सर्वभूतानां काम्योपह्वये श्रियं मनसत्काममाकोतिं भवति सत्यमहीमहि हरिणां रूपमन्यस्य महि श्रीश्रयतां यशः
कर्दमेन प्रजा भूता मयि संभव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् अपसृजन्तु सिद्धानि जित्रीतव समे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां पुष्करिणीं यष्टिं चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीं मनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दाश्वस्थानं
अत्यंत तेन अपरे भेजामि भक्ति ऋणं कृपणान्तर्गतम्